ॐ भूर्भुवः स्वः ॐ भूर्भुवस्वः भूम्नावृथिवीव वर्णादस्यास्ति पृथिवीदेव यजने ॐ बुद्बुद्ध्य स्वाग्ने प्रतिजागृहे त्वमिष्टापूर्ते संसृजे धामयन् च अस्मिन् सधस्ते अद्भुतकरस्मिन् विश्वे देवा यजमानश्च सीदता ॐ अयं दैवात्मा जातवेदस्ते नित्यस्ववर्धस्व चेतवरुदय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नानागेन समेदय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ समिदाग्निं दुहस्य दावृतेर्बोधयतादिदिम् अस्मिन् हव्याजुहोदन ॐ सुसमेधाय शोचिसे घृतं तीव्रं जुहोदन अग्नये जातवेदसे स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ तन्कासमिद्भिरङ्गिरो घृतेन वर्धयामसि बृहश्चोचाय विष्ण्या स्वाहा इदमग्नये अङ्गिरसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः ॐ अयं दैवा आत्मा जातवेदस्ते निध्यस्ववर्धस्य चेदवर्धयतास्मात् प्रजया पशुभिर्ब्रह्मवर्चसे नानाजेन समेधय स्वाहा इदमग्नये जातवेदसे इदन्नमः अधितेनुमन्यस्व अनुमतेनुमन्यस्व सरस्वत्यनुमन्यस्व देवसविता प्रसुवयज्ञं प्रसुवयज्ञ प्रतिम्भगाय दिव्यो गन्धर्वाकेतको केतन्न पुनातु वाचः स्वनिर्वाचं न स्वदतु ॐ अग्नये स्वाहा इदमग्नये इदन्नमः ॐ सोमाय स्वाहा इदं सोमाय इदन्नमः మీరందరూ కూడా స్వాహ అన్నప్పుడు స్వాహ అనండి. కనీసం అదొక్కటి అనండి, స్వాహ అనండి. ఓం
इन्द्राय ॐ प्रजापतये स्वाहा इदं प्रजापतये धन्नमः ॐ इन्द्राय स्वाहा इन्द्राय इदं नमः ॐ अग्नि ज्योतिर्ज्योतिरग्नि स्वाहा ॐ अग्निर्वक्षो ज्योतिर्वक्ष स्वाहा ॐ स्वाहा ॐ सजो देवेन सवित्रा सजो रात्रेन्द्रवत्या जुषाणो अग्निर्वेतो स्वाहा ॐ भूरग्नये प्राणाय स्वाहा इदमग्नये प्राणाय इदं नमः ॐ भुवर्वायवे अपानाय स्वाहा वायवे अपानाय इदं नमः ॐ स्वरादित्याय व्यानाय स्वाहा आदित्याय व्यानाय इदं नमः ॐ भुवस्वरग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा इदमग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्यः इदं नमः ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरों स्वाहा ॐ यां मेधां देवगणाः पितरचोपासते दयामामज्जनैधयाग्ने मेधाविनं कुरु स्वाहा ॐ विश्वानि देव सवितर्दुरितानि वरासुवायद्भद्रं तन्नासुवः स्वाहा ॐ अग्नेनय सुपधाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम स्वाहा ॐ स्तुतामया वरदा वेदमाता प्रचोदयन्तामावमानी विजानाम् आयो प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकं स्वाहा इदं गायत्र्यै इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् इदं सवित्रे इदं नमः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं सवित्रे इदं नमः द्यौः शान्ता पृथिवी शान्तमिदमुर्वन्तरिक्षं शान्ता बुधन्वतीरापः शान्ता न सन्तोषति स्वाहा
स्वाहा इयं या परमेष्टिनी वाग्देवी ब्रह्म संशिता ययैव ससृजे घोरं तयैव शान्तिरस्तु नः स्वाहा इदं यत् परमेष्टिनं मनोवां ब्रह्म संशितं येनैव ससृजे घोरं तेनैव शान्तिरस्तु नः स्वाहा इमानि यानि पञ्चेन्द्रियाणि मनःशिष्टानि मे हृदि ब्रह्मणा संशितानि यैरेव ससृजे घोरं तैरेव शान्तिरस्तु नः स्वाहा शन्नो मित्रा शं वरुणः शं विष्णो शं प्रजापतिः शन्न इन्द्रो बृहस्पतिः शन्नो भवत्वर्यमः स्वाहा शन्नो मित्रा शं वरुणः शं विवस्वांशमन्तकः उत्पाताः पार्थिवान्तरिक्षाः शन्नो दिविचराग्रहाः स्वाहा शन्नो भूमिर्वेप्यमाना शमुल्कानिर्हतं च यत् शङ्गावो लोहितक्षीराः शम्भोमिरवति यतिः स्वाहा ॐ नक्षत्रमुल्काभिहतं शमस्तु नः शन्नो विचाराः शमुसन्तु कृत्याः शन्नो निपाता वल्गाः शमुल्कादेशोपसर्गाः शमुनो भवन्तु स्वाहा ॐ शन्नो ग्रहाश्चान्द्रमसाः शमादित्यश्च राहुना शन्नो मृत्युर्धूमकेतुः शं रुद्रास्तिग्मतेजसः स्वाहा ॐ शं रुद्राः शं वसवः शमादित्याः शमग्नयः शन्नो महर्षयो देवाः शं बृहस्पतिः स्वाहा ब्रह्म प्रजापतिर्धाता लोकावेदाः सप्त ऋषयोऽग्नयः तैर्मैकृतं स्वस्तयनमिन्द्रो मे शर्म यच्छतु ब्रह्मा मे शर्म यच्छतु विश्वे मे देवाः शर्म यच्छन्तु सर्वे मे देवाः शर्म यच्छन्तु स्वाहा यानि कानिचित् शान्तानि लोके सप्त ऋषयो विदुः सर्वाणि शम्भवन्तु मे शं मे अस्व भयं मे अस्तु स्वाहा पृथिवी शान्तिरन्तरिक्षं शान्तिर्योः शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे मे देवाः शान्तिः सर्वे मे देवाः शान्तिः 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 शान्तिभिः ताभिः शान्तिभिः सर्वशान्तिभिः शमयामोऽहं यदि अघोरं यदि अक्रूरं यदि अपापं तच्छान्तं तच्छिवं सर्वमेव शमस्तु नः स्वाहा इदं शान्तये धन्नमम यजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता स्वाहा रुद्रायै धन्नमः ॐ विश्वानि देवसरितदुरितानि परासुभाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देवसरितदुरितानि परासुभाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देवसवितदुरितानि परासुभाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देवसवितदुरितानि परासुभाय भद्रं तन्नासुव
स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव ॐ विश्वानि देव सवितर्दुरितानि परासुवाय भद्रं तन्नासुव स्वाहा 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 इदं सवित्रे ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा वसो पवित्रमसि शतधारं वसो पवित्रमसि सह